முதல்ல இருந்து நான் சொல்றேன். ஓகே. ब्रह्मविदा आप्नोति परम्. 1 minute. గురుజీ ఎంత స్తోత్రం ఇది ఎంత ఇది ఎదులో வருது ఆనందవల్లి. బ్రహ్మవిదా నోతి పరం బ్రహ్మవిదా నోతి పరం తదేశాభ్యుక్తా తదేశాభ్యుక్త సత్యం జ్ఞానమనంతం బ్రహ్మ. సత్యం జ్ఞానమనందం బ్రహ్మ. సత్యం జ్ఞానమనందం బ్రహ్మ. యో వేద నిహితం గుహాయాం పరమే వ్యోమన్. యో వేద నిహితం గుహాయాం పరమే వ్యోమన్. యో వేద నిహితం గుహాయాం పరమే వ్యోమన్. సోష్ణుతే సర్వాన్ కామాన్ సహ. உங்களுக்கு கேட்கலையா? நான் பேசுறது கேக்குறதா? సోష్ణుతే సర్వాన్ కామాన్ సహ. இப்பதான் வருது. ரிப்பீட் பண்ணலாமா? సోష్ణుతే సర్వాన్ కామాన్ సహ. సోష్ణుతే సర్వాన్ కామాన్ సహ. సోష్ణుతే సర్వాన్ కామాన్ సహ. బ్రహ్మణా విపశ్చితేతి. బ్రహ్మణా విపశ్చితేతి. బ్రహ్మణా విపశ్చితేతి. తస్మాద్వా ఏతస్మాదాత్మన ఆకాశః సంభూతః. తస్మాత్వా ఏతస్మాదాత్మన ఆకాశః సంభూతః. తస్మాత్వా ఏతస్మాదాత్మన ఆకాశః సంభూతః. ఆకాశాద్వాయుః. ఆకాశాత్ వాయుః. ఆకాశాత్ వాయుః. వాయోరగ్నిః. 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 అగ్నేరాపః. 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 అద్యః పృథివీ. అద్య పృథివీ. అద్య పృథివీ. పృథివ్యా ఓషధయః. పృథివ్యా ఓషధయః. పృథివ్యా ఓషధయః. ఓషధీభ్యోన్నం. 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 అన్నాత్ పురుషః. అన్నాత్ పురుషః. అన్నాత్ పురుషః. సవాయేష పురుషవిద ఏవ. సవా ఏష పురుషోరన్నరసమయ. సవాయేష పురుషోన్నరసమయః. సవా ఏష పురుషోన్నరసమయః. సవా ఏష పురుషోన్నరసమయః.
तस्येदमेव शिरः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयं दक्षिणपक्षः अयं दक्षिणपक्षः अयमुत्तरः पक्षः अयमुत्तरपक्षः अयमुत्तरपक्षः अयमात्मा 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 इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति जी अन्नाद्वै प्रजा प्रजायन्ते अन्नात् वै प्रजा प्रजायन्ते अन्नात् वै प्रजा प्रजायन्ते याकाश्च पृथिवीगश्रुताः यागाश्च पृथिवीगुश्रिताः यागाश्च पृथिवीगुश्रिताः अतो अन्नेनैव जीवन्ति अतो अन्नेनैव जीवन्ति अतो अन्नेनैव जीवन्ति अतैनदपि यन्त्यन्ततः अतैनदपि यन्त्यन्ततः अदैव न वियन्त्यन्ततः अन्नकुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सदौषधमुच्यते तस्मात् सदौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति सर्वं वै तेन्नमाप्नुवन्ति सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते एन्नं ब्रह्मोपासते एन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते चादान्यन्येन वर्धन्ते चादान्यन्येन वर्धन्ते अद्यतेति च भूतानि अद्यतेति च भूतानि अद्यतेति च भूतानि सरोजा जी धन्यवाद जी तस्मादन्नं तदुच्यत इति तस्मादन्नं तदुच्यत इति तस्मादन्नं तदुच्यत इति सरोजा नारायण
मासभावती जी நான் கூப்பிடுறேன் तस्मादन्नं तदुच्यत इति தஸ்மாதன்னம் எந்த பேஜ்? தஸ்மாதன்னம் ததுச்யத இதி. தஸ்மாதன்னம் ததுச்யத இதி. तस्माद्वा एतस्मादन्नरसमयात् तस्मात् वा एतस्मादन्नरसमयात्. तस्मात् वा एतस्मात् अन्नरसमयात्. अन्योन्तर आत्मा प्राणमयः अन्यो अन्तर आत्मा प्राणमयः. अन्यो अन्तर आत्मा प्राणमयः. तेनैष पूर्णः तेनैष पूर्णः. तेनैष पूर्णः. स वा एष पुरुषविद एव स वा एष पुरुषविद एव. स वा एष पुरुषविद एव. तस्य पुरुषविदताम् तस्य पुरुषविदताम्. तस्य पुरुषविदताम्. अन्वयं पुरुषविदः अन्वयं पुरुषविदः. अन्वयं पुरुषविदः. तस्य प्राण एव शिरः तस्य प्राण एव शिरः तस्य प्राण एव शिरः. तस्य प्राण एव शिरः. व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः. व्यानो दक्षिणः पक्षः. अपान उत्तरः पक्षः अपान उत्तरः पक्षः. अपान उत्तरः पक्षः. आकाश आत्मा आकाश आत्मा. आकाश आत्मा. पृथिवी पुच्छं प्रतिष्ठा पृथिवी पृच्छं प्रतिष्ठा. पृथिवी पृच्छं प्रतिष्ठा. पृथिवी पुच्छं प्रतिष्ठा पृथिवी पृच्छं प्रतिष्ठा. पृथिवी पुच्छं प्रतिष्ठा. पृथिवी पुच्छं प्रतिष्ठा. तदप्येष श्लोको भवति तदप्येष श्लोको भवति. तदप्येष श्लोको भवति. मासभावती प्राणं देवा गुरुजी। अनुप्राणन्ति प्राणं देवा अनुप्राणन्ति. प्राणं देवा अनुप्राणन्ति. मनुष्या पशवश्च ये मनुष्या पशवच्छये. मनुष्या पशवच्छये. प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः. प्राणो हि भूतानामायुः. तस्मात् सर्वायुषमुच्यते तस्मात् सर्वायुषमुच्यते. तस्मात् सर्वायुषमुच्यते. सर्वमेव त आयुर्यन्ति सर्वमेव त आयुर्यन्ति. सर्वमेव त आयुर्यन्ति. ये प्राणं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते. ये प्राणं ब्रह्मोपासते. ये प्राणं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते. ये प्राणं ब्रह्मोपासते. प्राणो हि भूतानामायुः प्राणो हि भूतानाम् आयुः. प्राणो हि भूतानाम् आयुः. तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति.
तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् तस्मात्वा एतस्मात् प्राणमयात् तस्मात्वा एतस्मात् प्राणमयात् वेंकटरामन जी अन्योन्तर आत्मा मनोमयः अन्योन्तर आत्मा मनोमयः अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदथा तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य यजुरेव शिरः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः सामोत्तरः पक्षः आदेश आत्मा आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अतर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति विजि जी विज्ञ यथो वाचो निवर्तन्ते हरि ओम जी यथो वाचो निवर्तन्ते अप्राप्य मनसा सह अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् न बिबेति कदाचनेति न बिबेति कदाचनेति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः विजयमाला जी स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य
पुरुषविदधाम् तस्य पुरुषवितताम् तस्य पुरुषवितताम् अन्वयं पुरुषविदः अन्वयं पुरुषवितः अन्वयं पुरुषवितः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः ऋतं दक्षिणः पक्षः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः सत्यमुत्तरः पक्षः सत्यमुत्तरः पक्षः योग आत्मा योग आत्मा योग आत्मा महपुच्छं प्रतिष्ठा महः पुच्छं प्रतिष्ठा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ततप्येष श्लोको भवति ततप्येष श्लोको भवति तदप्येष श्लोको भवति ततप्येष श्लोको भवति श्लोको भवति ततप्ये சொல்லுங்க ततप्येष श्लोको भवति जयलक्ष्मी रामचंद्रन जी विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च कर्माणि तनुतेऽपि च कर्माणि तनुतेऽपि च विज्ञानं देवा सर्वे विज्ञानं देवा सर्वे विज्ञानं देवा सर्वे ब्रह्मज्येष्ठमुपासते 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 विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते तस्माच्चेन्न प्रमाद्यते तस्माच्चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा शरीरे पाप्मनो हित्वा शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति सर्वान् कामात् समश्नुत इति सर्वान् कामात् समश्नुत इति सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति सर्वान् कामात् समश्नुत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् बालसुब्रह्मण्यन जी अन्योन्तर आत्मानन्दमयः अन्योत्तरात्मानन्दमयः अन्योत्तरात्मानन्दमयः
तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः तवायेष पुरुषविद एव सभायेष पुरुषविदः सभायेष पुरुषविद एव तवायेष पुरुषविद एव सभायेष पुरुषविद एव सभायेष पुरुषविद एव तस्य पुरुषविदताम् तस्य पुरुषविदधाम् तस्य पुरुषविदधाम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः मोदो दक्षिणपक्षः मोदो दक्षिणपक्षः प्रमोद उत्तरः पक्षः प्रमोद उत्तरपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा आनन्द आत्मा आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तप्येषो श्लोको भवति तदप्येषो श्लोको भवति तदप्येष श्लोको भवति तदप्येषो श्लोको भवति तदप्येषो श्लोको भवति भुवनेश्वरी जी असन्नेव स भवति असन् असन्नेव स भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् असद्ब्रह्मेति वेद चेत् असत् ब्रह्मेति वेद चेत् वेद अ- चेत् अस्ति ब्रह्मेति चेद्वेद अस्ति ब्रह्मेति चेत् वेदः अस्ति ब्रह्मेति चेत् वेदः वेद अस्ति ब्रह्मेति चेद्वेद अस्ति ब्रह्मेति चेत् वेद अस्ति ब्रह्मेति चेत् वेद सन्तमेनन्ततो विदुरिति सन्तमेनं ततो विदुरिति सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य यः पूर्वस्य अथातोऽनुः प्रश्नाः अतातोऽनुप्रश्नाः अतातोऽनुप्रश्नाः उता विद्वा नमुं लोकं प्रेत्य उदा विद्वानमुं लोकं प्रत्य उदा प्रेत्य प्रेत्य उदा विद्वानमुं लोकं प्रेत्य कश्चन गच्छति कश्चन कश्यति कश्चन कश्यति गच्छति इश्ल च इच्छ च okay. कश्चन गच्छति कश्चन कच्छति कश्चन कश्चन कच्छति आहो विद्वानमुं लोकं प्रेत्य
आहो विद्वानमुं लोकं प्रेत्य आहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता कश्चित् कश्चित् समश्नुता कश्चित् समश्नुता सोकामयत शोकामयत शोकामयत गोपालं जी बहुस्यां प्रजा ये येति बहुस्यां प्राजयेयेति बहुस्यां प्राजयेयेति बहुस्यां प्रजा ये येति बहुस्यां प्राजयेयेति प्रजा बहुस्यां प्राजयेयेति ततपोतप्यत सदबोधप्यत सदबोधप्यत सतपस्तप्त्वा सदबसत्वा सदबसत्वा सतपस्तप्त्वा सदबसत्वा सदबसत्वा इदगुं सर्वमसृजत इदहुं सर्वमसृजत इदहुं सर्वमसृजत यदिदं किञ्च यदिदं किञ्च यदिदं किञ्च तत्सृष्ट्वा तत्दृष्ट्वा तत्दृष्ट्वा तदेवानुप्राविशत् तदेवानुप्राविशत् तदेव तदेव तदे ஒரு நிமிஷம் तदेवानुप्राविशत् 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 तदनुप्रविश्य तदनुप्रविश्य सच्चत्यच्छाभवत् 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 निरुक्तं च निरुक्तं सा निरुक्तं च निरुक्तं सानिकृतं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं च सत्यमवत् सत्यं च नृतं च सत्यमवत् सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं सत्यमवत् सत्यं च नृतं च सत्यं च नृतं च सत्यं च नृतं च सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं च सत्यमवत् सत्यं च नृतं च सत्यमवत् यदिदं किञ्च यदिदं किञ्च यदिदं किञ्च तत्सत्यमित्याचक्षते तत्सत्यमित्याचक्षते
तत् सत्यमित्याचक्षते तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् असत्वा इतमग्र आसीत् असत्वा इतमग्र आसीत् ततो वै सदजायत ततो वै सतजायत ततो वै सतजायत ततात्मानगस्वयमकुरुत ततात्मानग स्वयमकुरुतः वृत ततात्मानग स्वयमकुरुत ततात्मानगस्वयमकुरुत ततात्मानग स्वयमकुरुत ततात्मानस्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतम् यद्वै तत्सुकृतम् यद्वै तत्सुकृतम् रसो वै सः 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 रसगृह्येवायं लब्ध्वानन्दी भवति रसगुह्येवायं लब्ध्वानन्दी भवति रसगुह्येवायं लब्ध्वानन्दी भवति रसगृह्येवायं लब्ध्वानन्दी भवति रसगुह्येवायं लब्ध्वानन्दी भवति रसगुह्येवायं लब्ध्वानन्दी भवति करेक्ट को ह्येवान्यात्कः प्राण्यात् को ह्येग्वान्यात् खभ्राण्यात् को ह्येवान्यात्यकप्राण्यात् को ह्येवान्यात्कः प्राण्यात् को ह्येवान्यात् कप्राण्यात् को ह्येवान्यात् कप्राण्यात् यदेष आकाश आनन्दो न स्यात् यतेष आकाश आनन्दो न स्यात् यतेष आकाश आनन्दो न स्यात् येष ह्येवानन्दयाति येष ह्येवानन्तयाति येष ह्येवानन्तयाति यदा ह्येवैष एतस्मिन् दृश्ये यथा ह्येवैष एतस्मिन् न तत्सृष्ये यदा ह्येवैष यथा ह्येवैष यथा ह्येवैष एतस्मिन् दृश्ये एतस्मिन्न दृश्ये एतस्मिन्न दृश्ये अनात्मे अनिरुक्ते अनात्म्येन नृक्ते अनात्म्ये निकृद्धे अनात्मे निरुक्ते अनात्म्ये निरुक्ते अनात्म्ये निरुक्त्ये अनिलयने भयम् अनिलयने भयम् अनिलयने भयम्
प्रतिष्ठां विन्दते प्रतिष्ठां विन्दते प्रतिष्ठां विन्दते अनिरुक्ते निलयने भयं प्रतिष्ठां विन्दते अनिरुक्ते निलयने भयं प्रतिष्ठां विन्दते अनिरुक्ते निलयने भयं प्रतिष्ठां विन्दते ये तस्मिन्नदृश्येनात्मे निरुक्ते एतस्मिन्न श्रुत्येनाप्या निकृते ये एतस् ये तस्मिन्नदृश्येनात्मे निरुक्ते एतस्मिन्न श्रुत्येनात्म्ये निकृते करेक्ट ये तस्मिन्नदृश्येनात्मे निरुक्ते एतस्मिन्न श्रुते एतात्म्ये निकृते करेक्ट ये तस्मिन्नदृश्ये नदृश्ये ओके एतस्मिन्नदृश्ये एतस्मिन्नदृश्ये अनात्मे निरुक्ते अनात्म्ये निकृते निरुक्ते अनात्म्ये निरुक्ते ये तस्मिन्नदृश्येनात्मे निरुक्ते एतस्मिन्नदृश्येनाम्ये अनाद्ये निकृते एतस्मिन्नश्रुते नश्रुते இன்னொரு தடவை சொல்லிருங்க if you don't mind ये तस्मिन्नदृश्येनात्मे निरुक्ते एतस्मिन्नदृश्येनात्म्ये निरुक्ते एतस्मिन्नदृश्येनात्म्ये निरुक्ते यदा ह्येवैषये तस्मिन्नदृश्येनात्मे निरुक्ते यथा ह्येवैषये तस्मिन् न तृष्येनात्म्ये निरुक्ते यथा ह्येवैषये तस्मिन् न तृष्येनात्म्ये निरुक्ते अनिलयने भयं प्रतिष्ठां विन्दते अनिलयने भयं प्रतिष्ठां विन्दते अनिलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैषये तस्मिन्नदृश्येनात्मे निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यथा ह्येवैषये तस्मिन् न तृष्येतानां निकृते निलयने भयं प्रतिष्ठां विन्दते यथा ह्येवैषये तस्मिन् न तृष्येनाद्ये निकृते निलयने भयं प्रतिष्ठां विन्दते निकृते निरुते निरुक्ते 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 यथा ह्येवैषये तस्मिन् न तृष्येनाद्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते जयेन्द्रजी आतासो भयं गतो भवति जयेन्द्रजी आदर्शो भयं ततो भवति आदर्शो भयं ततो भवति आतासो भयं गतो भवति आदर्शो भयं ततो भवति आदर्शो भयं ततो भवति यदा ह्येवैष यदा ये तस्मिन्नुदर
वेदस्मिन् उदर मन्तरं कुरुते मन्तरं गुरुते मन्तरं गुरुते एतस्मिन्नुदरमन्तरं कुरुते मन्तरं गुरुते वेदस्मिन् उदर मन्तरं गुरुते यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते आये चाये तस्मिन् उदरमन्तरं गुरुते यदा ये श्वैष ये तस्मिन् उदरमन्तरं गुरुते यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते ता ये वै च ये तस्मिन् उदरमन्तरं कुरुते यदा ये श्वैष ये तस्मिन् उदरमन्तरं कुरुते अत तस्य भयं भवति तस्य भयं भवति अथ तस्य भवं भयति तत्त्वेव भयं तत्त्वेव भयं विदुषो मन्वानस्य विदुषो मन्वानस्य तत्त्वेव भयं विदुषो मन्वानस्य तत्त्वेव भयं विदुषो मन्वानस्य तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति शेष श्लोको भवति तदशेष श्लोका भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति इवरिगे recording on para next Monday we will chant together till this அதுக்கப்புறம் we will proceed further no ஒரு bit தான் இருக்கு கொஞ்சம் தான் இருக்கு okay முடிச்சிட்டு அப்புறம் then we will go to Brihivali okay we will start we will read to the class next week okay Om Shanti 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 Yadakshara Padabhrashtam Matra Hinam Tigat Bhavet Tatsarvam Kshamyatam Deva Narayana Namostute Visargabindu Matrani Padapadakshirani Cha Nyunani Chatirikhtani Samaksha Purushottama Anyata Sharanam Nasti Tvameva Sharanam Mama Tasmat Karunya Bhavena Raksha Raksha Maheshwara Harihi Om Tatsat Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavasishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om ధన్యవాదాలు గురుజీ Hari Om ధన్యవాదాలు Hari Om. పునర్మిలామः నమస్కారం Hari Om Hari Om. Hari Om Hari Om. Hari Om Hari Hari Om. Hari Om.